श्रीमन महागणाधिपतये नमः सदा वृंदारकोद्वृंदानंदसंदोहदायकं अमंदमंगलागारं वंदे शंकरनंदनं सर्वेश सर्वभूतात्मन सर्वसर्वाश्रयाच्युत प्रसीद विष्णो भक्तानां व्रजनो दृष्टिगोचरम् अथ श्री दीनबन्ध्वष्टकम् यस्मादिदं जगदुदेति चतुर्मुखाद्यं यस्मिन्नवस्थितमशेषमशेषमूले यत्रोपयाति विलयं च समस्तमन्ते दृग्गोचरो भवतु मेद्य स दीनबन्धुः चक्रं सहस्रकरचारुकरारविन्दे गुर्वी गदादरवरश्च विभाति यस्य पक्षीन्द्रपृष्ठपरिरोपितपादपद्मो दृग्गोचरो भवतु मेद्य स दीनबन्धुः येनोद्धृता वसुमती सलिले निमग्ना नग्ना च पाण्डववधूः स्थगितादुकूलैः सम्मोचितो जलचरस्य मुखाद् गजेन्द्रो दृग्गोचरो भवतु मेद्य स दीनबन्धुः यस्यार्द्रदृष्टिवशतस्तु सुराः समृद्धिं कोपेक्षणेन दनुजा विलयं व्रजन्ति भीताश्चरन्ति च यतोऽर्कयमानिलाद्याः दृग्गोचरो भवतु मेद्य स दीनबन्धुः गायन्ति सामकुशला यमजं मखेषु ध्यायन्ति धीरमतयो यतयो विविक्ते पश्यन्ति योगिपुरुषाः पुरुषं शरीरे दृग्गोचरो भवतु मेद्य स दीनबन्धुः आकाररूपगुणयोगविवर्जितोऽपि भक्तानुकम्पननिमित्तगृहीतमूर्तिः यः सर्वगोऽपि कृतशेषशरीरशय्यो दृग्गोचरो भवतु मेद्य स दीनबन्धुः यस्याङ्घ्रिपङ्कज मनिद्रमुनीन्द्रवृन्दैराराध्यते भवदवानलदाः शान्त्यै सर्वापराधमभिचिन्त्य ममाखिलात्मा दृग्गोचरो भवतु मेद्य स दीनबन्धुः यन्नाम कीर्तनपरः स्वपचोऽपि नूनं हित्वाखिलं कलिमलं भुवनं पुनाति दग्ध्वा ममाघमखिलं करुणेक्षणेन दृग्गोचरो भवतु मेद्य स दीनबन्धुः
दीनबन्ध्वष्टकं पुण्यं ब्रह्मानन्देन भाषितं यः पठेत् प्रयतो नित्यं तस्य विष्णुः प्रसीदति इति श्रीमत्परमहंस स्वामी ब्रह्मानन्दविरचितं श्रीदीनबन्ध्वष्टकं सम्पूर्णम् अथ श्रीकृष्णाष्टकम् श्रियाश्लिष्टो विष्णुः स्थिरचरगुरुर्वेदविषयो धियां साक्षी शुद्धो हरिरसुरहन्ताब्जनयनः गदीशङ्खीचक्री विमलवनमाली स्थिररुचिः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः यतः सर्वं जातं वियदनिलमुख्यं जगदिदं स्थितौ निःशेषं योऽवति निजसुखांशेन मधुहा लये सर्वं स्वस्मिन् हरति कलया यस्तु स विभुः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः असूनायम्यादौ यमनियममुख्यैः सुकरणैर्निरुध्येदं चित्तं हृदि विलयमानीय सकलम् यमीड्यं पश्यन्ति प्रवरमतयो मायि नमसौ शरण्योल्लोकेशो मम भवतु कृष्णोऽक्षिविषयः पृथिव्यां तिष्ठन्यो यमयति महीं वेदनधरा यमित्यादौ वेदो वदति जगतामीशममलम् नियन्तारं ध्येयं मुनिसुरनृणां मोक्षदमसौ शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः महेन्द्रादिर्देवो जयतिदिति जान्यस्य बलतो न कस्य स्वातन्त्र्यं क्वचिदपि कृतौ यत्कृतिमृते वलारातेर्गर्भं परिहरति योऽसौ विजयिनः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः विनायस्य ध्यानं व्रजति पशुतां सूकरमुखां विनायस्य ज्ञानं जनिमृतिभयं याति जनता विनायस्य स्मृत्या कृमिशतजनिं याति स विभुः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः नरातङ्कोऽतङ्कः
शरण शरणो भ्रांति हरणो घनश्यामो वामो ब्रज शिशु वयस्योर्जुन शखः स्वयंभूर्भूतानां जनक उचिताचार सुखदः शरण्यो लोकेशो मम भवतु कृष्णोक्षि विषयः यदा धर्मग्लानिर्भवति जगतां क्षोभकरणी तदा लोकस्वामी प्रकटित बपुः सेतुधृदजः सतां धाता स्वच्छो निगमगणगीतो व्रजपतिः शरण्यो लोकेशो मम भवतु कृष्णोक्षि विषयः इति हरिरखिलात्मा राधितः शंकरेण श्रुतिविशदगुणोऽसौ मातृमोक्षार्थमाद्यः यतिवरनिकटे श्रीयुक्त आविर्बभूव स्वगुणवृत उदारः शङ्खचक्राब्जहस्तः इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ कृष्णाष्टकं सम्पूर्णम् नयन विषयमोकहु भयौ सो समस्त सुखमूल सबहि लाभु जगजीवकः भये ईशु अनुकूल राम लखन सिय रूप निहारी पाय नयन फल होइ सुखारी सजल बिलोचन पुलक शरीरा सब भय मगन देखि दौ वीरा